हरिः ॐ तृतीयस्यामितो दिवि सोमासीदितं गायत्र्याहरत् तस्य पर्णमुच्छिद्यत तत्तदोन्रोऽभवत् तत्पर्णस्य पर्णत्वं ब्रह्म वै पर्णः यत्पर्णशाखया वत्सानपाकरोति ब्रह्मणैवैनानपाकरोति गायत्रो वै पर्णः गायत्रावशवः तस्मात् त्रीणि पर्णस्य बलाशाली त्रिपदा गायत्री यत्पर्णशाखया आगा प्रार्पयति स्वयैवैना देवतया प्रार्पयति यं कामयेतापशुस्यादिति अपर्णां तस्मै शुष्काग्रावाहरित् अपशुरेव भवति यं कामयेदपशुमाध्यादिति बहुपर्णां तस्मै बहुशाखामुमाहरित् पशुमन्तमेवैनं करोति यत्प्राचीमा अरेद् देवलोकमभिजयेद् यदोची मनुष्यलोकं प्राचीमुदीचीमाहरति उभयोर्लोकयोरभिजित्यै इषेत्वोर्जेत्तेत्वाः इषमेवोर्जं यजमाने ददाति वायवस्तेत्याह वायुर्वा अन्तरिक्षात् साध्यक्षा अन्तरिक्षदेनत्या खलु वै पशवः वायवः एवैनान् परिददाति प्रवाहेनानेता करोति यदाह वायवं येच्युपावस्तेत्याह यजमाना एव पशून् बहुभयः पवदे देवो वत्सविता प्रार्पयत्वित्याह प्रसूत्यै श्रेष्ठतमाय कर्मणे इत्याह यज्ञो हि श्रेष्ठतमं कर्म तस्माद्देवमाह आप्यायद्वमग्निया देवभागमित्याह वत्सेभ्यश्च वा एता पुरा मनुष्येभ्यश्चाप्यायन्त देवेभ्य एवैवाह इन्द्रायाप्यायते ऊर्जस्वती पयस्वतीरित्याह ऊर्जहं हि वयस्वं भरन्ति प्रजापतिरणमेवा आयुष्मा इत्याह प्रजाच्चैमावस्वेह ईशतमा अंशो इत्याहुक्तैरुद्रस्य हेतिः परिवोर्णकृत्याः रुद्रादेव्यैनास्त्रायते ध्रुवा अस्मिन् गोपुत्रोः स्यातः बहिरित्याह ध्रुवा एवास्मिन् भगी करोति यजमानस्य पशुं बाहीत्याह पशूनां गोपीताय तस्मात् स्वायं पशव उपसमावर्धन्ते अनदस्सादयति गर्भाणां दृष्ट्या अप्रसादाय तस्मात् गर्भाः प्रजानां प्रसादुकाम् उपरीव निदधाति उपरीव हि सुवर्गो लोको सुवर्गलोकस्य नमस्ये हरिः ॐ करोति वशवो देवभागमित्याह करोति न च हरिः ॐ